हरि ओम हरि ओम हरि ओम। और ये सब। ओम शुभमाहुर्दमस्तु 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 शुभं कल्याणं भवन्तः। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतेभ्यः समरे पुण्डरीकाक्षं सदायाभ्यन्तरस्य सर्वं पवित्रमेति च त्रियासम्यं विधाय पुण्डरीकाक्षाय नमः पुण्डरीकाक्षाय नमः पुण्डरीकाक्षाय नमः विष्णवे नमः। हरिः ॐ ॐ भद्रमस्तु श्रियं चास्तु महालक्ष्मी प्रसीदतु वृक्षन्तु त्वां सदा देवः सम्पदः सन्तु सर्वदा सपत्न्यां विग्रहदातादिसत्यादिवद्रवा तमालपत्रमालोके निष्पदावा भवन्तु देवक्षतः पाङ्गुरोचन्ते रोचनानुभिः आयुष्मान् चिरञ्जीवी सदायुर्भवः। ॐ श्रेष्ठते लक्ष्मी च पत्न्यां अहोरात्रै पारसे नक्षत्राणि रूपमशिलौ व्याप्तं माताजी ना माताजी। कृष्णान्निशाणां सर्वलोकं मयि भाणां सौभाग्यवती घन एवन्तवती पुष्पवती भवः। हस्ते पुष्पं गृहीत्वा हरिः ॐ ॐ स्वस्ति नो विमितामश्विनां भगां स्वस्ति देव्यादितिर्निर्भणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति ज्यापृथिवी सुजैतुना स्वस्ताय वायुमुपब्रुवामहे सोमं स्वस्ति भुवनस्पतिं सर्वगणकं स्वस्ताय स्वस्ताय आदित्यासो भवन्तु नः। विश्वे देवानो अद्या स्वस्ताय वैश्वानरो वसुरग्निः स्वस्ताय देवा अभवन्ति भवः स्वस्ताय स्वस्ति नौ स्वस्ति मित्रावरुणा स्वस्ति पतेरेवति स्वस्ति न इन्द्रसाग्निसाः स्वस्ति नौ अतिवेद्रविः स्वस्ति पन्थामनुचरेण ओ जनता जानता संगमे महि स्वस्तायनं तारक्षं वरिष्ठने निम्नहदभूतं वायसं देवतानाम् असुरग्नमिन्द्रसखं समस्तु बृहद्यसौदाय निवारेण अङ्गौ मञ्चमङ्गिरसन्नयं च हौ स्वस्तात्रेयं मनसा च तारक्षं प्रियतपाणिः शरणं प्रपद्ये सति सम्बाधे स्वभयन्नौ अस्तु शुभमाङ्गल्यं दधातु। औमानौ भद्राकृतवौ जन्तौ विश्वतौ ददासौ अपरीतास उद्भिदाौ देवानौ यथा सदमिगप्रदे असन्नप्रायुवो रक्षतारौ दिवे दिवे देवानां भद्राशुमतिर्जो यतां देवानाग्वं निवर्ततां मां देवानाग्वं सख्यमुपसैति मा वयं देवान आयोः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमसिधं मां अर्यमणं वरुणगं सोममश्विना सरस्वती नः सुभगामयस्करतौ तन्नौ वातौ मयो भुवातु वेगजं तन्माता पृथिवी तद्पिता द्यौः तद्ग्रावणः सोमसुतौ मयो भुवः तदश्विना शृणुतन्नित्यायुवं तमीशानं जगतः सुखस्वतिं धियं जिन्वमवसे होमहे भयं मौखानो यथा वेदसा असदग्रधे रक्षता आयुरदत्तः स्वस्ताय स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न भारतो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु स्वामरुताः स्वस्ति मातरः शुभं जावानो विदधे भुजगमयः अग्निजुवामनवाौ सूर्यचक्षसौ विश्वेनो देवा अवसागमन्यः। ॐ भद्रं कर्णेभिः शृणुयाम देवा। भद्रं पश्येमां स्थिरैरङ्गै तुष्टुवागुंसस्तनूभिर्यसेमहि वेदहितं यदायो। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं न पशुभ्यो गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहम जानि गर्भधमा त्वं जासि गर्भधं मा अम्बे अम्बिके अम्बालिके नमानयति कश्चन ससै च स्वकः सुभद्रिकां काम्पीलवासिनीं मा। शुभमुहूर्तमस्तु शुभमुहूर्तमस्तु शुभं कल्याणं भवन्तु। श्रीमन्महामङ्गलमूर्तये नमः। श्री गणेशाय नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। सुमुखौ चैकदन्तस्थौ कपिलो गजकर्णकः लम्बोदरस्य विकटौ विघ्ननाशो विनायकौ धूम्रकेतु गणाध्यक्षो बालचन्द्रो गजाननौ। द्वादशेतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटे चैव विघ्नदस्यो न जायते। विघ्नवल्ली पिठाराय श्रीगणाधिपतये नमः। महामङ्गलमूर्तये नमः। पुनः पुष्पं गृहीत्वा हरिः ॐ ब्रह्माणि कमलेन्द्र सौम्य वदनां माहेश्वरी लीलया कौमारी रिपुदर्पनाशन करी चक्रायुधा वैष्णवी वाराही घनघोर घरघर मुखी चन्द्री च वज्रायुधा चामुण्डा गणनाधरद्रसहिता रक्षन्तवो मातरः। श्रीगणपतिशैलभौर्यादि षोडशमातृकाभ्यो नमः। ॐ ब्रह्मा मुरारेश्वरान्तकारे भानौ शशि भूमिसुतो भुजसः गुरुः शुक्रौ शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ॐ आदित्यादि नवग्रहेभ्यो नमः। ॐ देवी प्रपरणार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वर पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणी नमोस्तुते। शरणागते नारदौ परित्राणपरायणे सर्वक्षार्ति हरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्योस्त्रायिणो देवी दुर्गे देवी नमोस्तुते। रोगानशेषानपहंसि तुष्टा पृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां नाश्रियां प्रियान्ते सर्वाबाधा प्रशमनं त्रिलोकेशाखिलेश्वरी एव व्यापार्य अस्मद्वैरी विनाशनं श्री महाकाली महालक्ष्मी महासरस्वती भगवती त्रिगुणात्मिकायै दिव्ये नमः। ॐ श्री दुर्गा भगवते नमः। हरि ओं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगध्यानगम्यं वन्दे विष्णुं भवोहरं सर्वलोके गणाभम्। ॐ श्री विष्णवे नमः। ध्यानार्थे पुष्पं समर्पयामि नमः। पुनः पुष्पं गृहीत्वा ॐ कारविन्दसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव। ओंकाराय वन्दे देवोमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे भूषणं बजा। मम्मी अम्मी चले गए, मम्मी अम्मी गए। पूजा।